कुलदेवी के इस चमत्कारी मंत्र के प्रभाव से आपके परिवार पर ऐसी कृपा बरसेगी कि साक्षात कुलदेवी आपके घर को धन का भंडार बना देंगी भक्तों। क्योंकि प्राचीन आध्यात्मिक मान्यताओं और शास्त्रों के अनुसार कुलदेवी हमारे वंश की वह परम शक्ति हैं जो न केवल हमारी रक्षा करती हैं बल्कि हमारे भाग्य की स्वामी भी होती हैं। शास्त्रों में उन्हें स्वर्ण प्रदात्री कहा गया है, जिसका अर्थ है वह माता जो सोने जैसी चमक और संपन्नता प्रदान करती हैं। जब कुलदेवी प्रसन्न होती हैं तो वे भक्त के घर से दरिद्रता के हर निशान को मिटाकर उसे वैभव और रत्नों के भंडार में बदल देती हैं। आज हम उसी कुलदेवी के दिव्य मंत्र का पाठ करेंगे जो आपके प्रारब्ध की आर्थिक बाधाओं को काटकर आपके कोष को शाश्वत रूप से भरने का सामर्थ्य रखता है। बस आप अपने कुलदेवी का ध्यान करें और इस मंगलकारी मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार श्रवण करें। आपकी कुलदेवी आपके घर को धन दौलत का भंडार बनाना प्रारंभ कर देंगी। भक्तों, सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण। रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदेप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदेप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदेप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदेप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदेप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण। रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते। नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ। श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय कुल स्वामिनी करुणा दृष्टिम मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीम शुभ दीप्तिम ताम दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय कुल स्वामिनी करुणा दृष्टिम मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीम शुभ दीप्तिम ताम दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय कुल स्वामिनी करुणा दृष्टिम मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीम शुभ दीप्तिम ताम दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय कुल स्वामिनी करुणा दृष्टिम मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीम शुभ दीप्तिम ताम दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय कुल स्वामिनी करुणा दृष्टिम मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीम शुभ दीप्तिम ताम दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु। वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदीप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिम मम कोशे अचंचलम आपूरय आपूरय। सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय। कुल स्वामिनी करुणा दृष्टिम मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभ दीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय। सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय। कुल स्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभ दीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय। सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय। कुल स्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभ दीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय। सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय। कुल स्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्ण प्रदात्रीं शुभ दीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसंपत्ति दायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचंचलम आपूरय आपूरय। सकल ऐश्वर्य द्वारम निष्कंटकम कुरु कुरु वैभवम दिव्य गत्या विस्तारय विस्तारय। कुल स्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय महाधन प्रदाय अविनाशी कोश वृद्धि करायै स्वाहा। स्वर्णप्रदात्रीं शुभदेप्तिं तां दिव्यरूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। स्वर्ण प्रदात्रीं शुभदीप्तिं तां दिव्य रूपां सदा दुःखनाशं तनोति गृहे या विभवं सुभक्ते नमामि कुलदेवीं समृद्धं प्रसन्नम्। ॐ श्रीं ह्रीं क्लीं कुलदेव्यै मम सदनं स्वर्णपूर्णं कुरु कुरु। मम प्रारब्धे स्थितां वित्ताभाव बाधां सदा विदारय विदारय नाशय नाशय। सर्वसम्पत्तिदायिन्यै जगदम्बायै अपार रत्न राशिं मम कोशे अचञ्चलम् आपूरय आपूरय। सकल ऐश्वर्य द्वारं निष्कण्टकं कुरु कुरु वैभवं दिव्यगत्या विस्तारय विस्तारय। कुलस्वामिनी करुणा दृष्टिं मम गृहे शाश्वत रूपेण धारय। महाधन प्रदाय अविनाशी कोश वृद्धिकरायै स्वाहा। यदि आप भी चाहते हैं कि कुलदेवी की कृपा से आपका घर हमेशा के लिए धन का भंडार बन जाए, तो अपने परिवार में एकता और प्रेम बनाए रखें और 11 से 108 दिनों तक रोज इस मंत्र पाठ को एक बार पूरा जरूर सुनें। वीडियो को लाइक शेयर करें और यदि आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब कर दरबार की घंटी जरूर बजाएं। अपने कुलदेवी पर भरोसा रखें, आपका जीवन हमेशा धन दौलत से भरा रहेगा। भक्तों।